यवर्णं तमसः परस्तात् त्वमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति परिमिच्छन्ति वेधसः यो देवेभ्यः भवति यो देवानः पूर्वो यो देवेभ्यो जातः तमोरुजाय ब्राह्मये ऋजं ब्राह्मीं जनयन्तः देवाग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा सन्वसे ग्रेश्च ते लक्ष्मीश्च अहोरात्रे पार्श्वे नक्षत्राणि रूपो तस्मिन् इष्टं मन्मण अमुं मनिषाण सर्वं मनिषाण तच्छयोरावृणीमहे गातुं ज्ञाय गातुं यज्ञपतये शैले स्वस्तिरस्वः स्वस्तिर्मानुषेभ्यः ओर्ध्वन्यगातु भेषजौ सिन्नाश्वस्तिपदे सञ्चतुष्पदे ॐ शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलु ब्रह्मासि त्वं साक्षादात्मासि नित्यो कृतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम्